लक्ष्मणकृता पदि सदैव गच्छताम् सन्नद्धः कवची खड्गिचावाणधरो इव गच्छन् मनोरथोऽस्माकं रामपादुसलक्ष्मणः रामो दाशरथि शूरो लक्ष्मणानुचरो बलि कारुतः पुरुषपूर्णः कौसल्यो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपन्नित्यमद्भुताद्यानिदा अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवासं सुवन्तिनां वेहि न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणात्मकं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्तं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणाहरिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय वदे रमान् श्रीराम राम रघुनंदन राम राम श्रीराम राम वरदाग्रज राम राम श्रीराम राम रणकर्कश राम राम